प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तं यावन्तो गृह्याः स्मस्तेभ्यः कमकरं पशूनागुं सर्वासि सर्व यजमानस्य सर्व मे यच्छैक एव रुद्रो न द्वितीयायतस्थ आखुस्ते रुद्रपशुस्तञ्जुष स्वैषते रुद्रभाग सहस्वस्राम्बिकया तञ्जुषस्व भेषजं गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजं यथा सती। सुगं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्र्यम्बकम् यथा न श्रेयसः करद्यधानो वस्य स करद्यधानः पशुमतः करद्यधानो व्यवसाययात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। एष ते रुद्रभागस्तञ्जुषस्वतेनावसेन परो मूजवतोतीह्यवततधन्वा पिनाकहस्तः कृत्तिवासाः। प्रतिपूरुषमेककपालान्निर्वपति जाता एव प्रजा रुद्रान्निरवदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रा निरवदयते एककपाला भवन्ति एकदैव रुद्रन्निरवदयते नाभिघारयति यदभिघारयेत्। अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशन्यन्ति। एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रन्निरवदयते। रुद्रो वा अपशुकाय आहुच्चैनातिष्ठत असौ ते पशुरिति निर्दिशेद्यन्विष्यात्। यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आखुस्ते पशुरिति ब्रूयात्। न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति। एष वा अग्नीनां षड्बीशो नाम अग्निवच्चेव जुहोति। मध्यमेन पर्णेन जुहोति। सृग्ध्येषा अथो खलु अन्तमेनैव होतव्यम्। अन्तत एव रुद्रन्निरवदयते। एष ते रुद्रभाग सहस्वस्राम्बिकयेत्याह शरद्वा अस्याम्बिकस्वसा तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सह शमयति। भेषजङ्गवयित्याह यावन्त एव ग्राम्या पशवः तेभ्यो भेषजं करोति। अवाम्बरुद्रमदिमहीत्याह आशिषमेवैतामाशास्ते। त्र्यम्बकं यजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वै तदाह। उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा। त्वा सजन्ति यथा जनं यतेव संकरोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवच्चै। अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हिच्चै प्रवाहेते स्माल्लोकाच्चवन्ते हेत्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेच्च निर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति विभ्राड्बृहत् पिबतु सौम्यं मध्वायुर्दध यज्ञवतावविकृतम् वातजूतो यो अभिरक्षति मना प्रजा पुपोष बहुधा विराजति। ॐ नमो भगवते रुद्राय प्रतिपूरुषं प्रतिपूरुषं विभ्राडिति नेत्रत्रयाय वंषट्।